दोस्तों, शारदीय नवरात्रि की शुरुआत हो रही है। नवरात्रि के 9 दिन बहुत ही पावन माने जाते हैं। इस दौरान माँ दुर्गा के 9 रूपों की पूजा की जाती है। यदि आप भी नवरात्रि में माँ भगवती दुर्गा की कृपा पाना चाहते हैं तो सिद्ध कुंजिका स्तोत्र का पाठ करें। सिद्ध कुंजिका स्तोत्र को परम कल्याणकारी माना गया है। मान्यता है कि इस स्तोत्र का पाठ करने से मनुष्य को सभी कष्टों से मुक्ति मिलती है और भक्त की सब मनोकामनाएं माँ भगवती माँ नव दुर्गा पूर्ण करती हैं। इस स्तोत्र में दिए गए मंत्र अत्यंत शक्तिशाली माने जाते हैं। इन मंत्रों में बीजों का समावेश है और बीज किसी भी मंत्र की शक्ति माने जाते हैं। धार्मिक मान्यता है कि यदि दुर्गा सप्तशती का पाठ आपको कठिन लगे या पढ़ने का समय न प्राप्त हो तो आपको सिद्ध कुंजिका स्तोत्र का पाठ करना चाहिए। दोस्तों, आपकी सरलता के लिए आज हम सिद्ध कुंजिका स्तोत्र का पाठ कर रहे हैं, तो चलिए सुनते हैं। अथ श्री सिद्ध कुंजिका स्तोत्रम्। शिव उवाच। शृणु देवी प्रविच्छामि कुंजिका स्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं किल्कं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरेव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं। पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनी। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाय ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी। क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे। अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रवीक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं किल्कं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाये ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रवीक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं किल्कं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनी जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाये ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं किल्कं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनी जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाये ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी। क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा। सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे। अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं किल्कं न रहस्यकं। न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं। पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा। इति मन्त्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि। नमः कैटभहारिण्ये नमस्ते महिषार्दिनि। नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाये ह्रींकारी प्रतिपालिका। क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी। वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी। क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा। सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे। अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा। इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाये ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं। स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा। इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाय ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीच्य चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं किल्कं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा। इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाय। ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐङ्कारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुङ्कारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा इति मन्त्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐङ्कारी सृष्टिरूपाये ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐङ्कारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुङ्कारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठ्यमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा। इति मन्त्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाये ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीचे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रविच्छामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं। पाठमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं शं लं छं फट् स्वाहा इति मंत्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाये ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी वीच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वुं वागधीश्वरी। क्रां क्रीं क्रूं कालिका देवी शां शीं शुं मे शुभं कुरु। हुं हुं हुंकारूपिण्ये जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं सं वीं दुं ऐं ह्रीं हं छं धीजाग्रं त्रोटय त्रोटय दीप्तिं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं कोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा।